पादारविन्दशतकम्। महिम्नः पन्थानं मदनपरिपन्थिप्रणयिनि प्रभुर्निर्णेतुं ते भवति यतमानोऽपि कतमः। तथापि श्रीकाञ्ची विहृतिरसिके कोऽपि मनसो विपाकस्त्वत्पादस्तुतिविधिषु जल्पाकयति माम्। गलग्राही पौरन्दरपुरवनी पल्लवरुचां धृतप्राथम्यानामरुणमहसामादिमगुरुः। समिन्धे बन्धूकस्तबकसहयुध्वा दिशि दिशि प्रसर्पन् कामाक्ष्याश्चरणकिरणानामरुणिमा। मरालीनां यानाभ्यसनकलनामूलगुरवे दरिद्राणां त्राणव्यतिकरसुरोद्यानतरवे। तमस्काण्डप्रौढिप्रकटनतिरस्कारपटवे जनोऽयं कामाक्ष्याश्चरणनलिनाय स्पृहयते। वहन्ती सैन्दूरीं सरणिमवनम्रामरपुरी पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा। त्रयी सीमन्तिन्यास्तनतटनिचोलारुणपटी विभान्ति कामाक्ष्याः पदनलिनकान्तिर्विजयते। प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडावियति गृहमेधीः मकरः। ययोः सान्ध्यां कान्तिं वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्या हृदयमपतन्द्रं विहरताम्। ययोः पीठायन्ते विबुधमुकुटीनां पटलिका ययोः सौधायन्ते स्वयमुदयभाजो भणितयः। ययोर्दासायन्ते सरसिजभवाद्याश्चरणयोः तयोर्मे कामाक्ष्या दिनमनुवरीवर्तु हृदयम्। नयन्ती सङ्कोचं सरसिजरुचं दिक्परिसरे सृजन्ती लौहित्यं नखकिरणचन्द्रार्धखचिता। कवीन्द्राणां हृत्कैरवविकसनोद्योगजननी स्फुरन्ती कामाक्ष्याश्चरणरुचिसन्ध्या विजयते। विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरं पुरस्तादानम्रे पुरविजयिनिस्मेरवदने। वयस्येव प्रौढा शिथिलयति या प्रेमकलहप्ररोहं कामाक्ष्याश्चरणयुगली सा विजयते। सुपर्वस्त्रीलोलालकपरिचितं षट्पदकुलैः स्फुरल्लाक्षारागं तरुणतरणिज्योतिररुणैः। भृतं कान्त्यं भोभिर्विसृमरमरन्दैः सरसिजैः विधत्ते कामाक्ष्याश्चरणयुगलं बन्धुपदवीं। रजःसंसर्गेऽपि स्थितमरजसामेव हृदये परं रक्तत्वेन स्थितमपि विरक्तैकशरणम्। अलभ्यं मन्दानां
दधदपि सदा मन्दगतितां विधत्ते कामाक्ष्याश्चरणयुगमाश्चर्यलहरीं जटालामञ्जीरस्फुरदरुणरत्नांशुनिकरैः निषीदन्ती मध्ये नखरुचिझरीकाङ्गपयसां जगत्त्राणं कर्तुं जननि मम कामाक्षि नियतं तपश्चर्यां धत्ते तव चरणपाथोजयुगळी तुलाकोटिद्वन्द्वक्वणितभणिता भीतिवचसोः विनम्रं कामाक्षी विसृमरमहः पाटलितयोः क्षणं विन्यासेन क्षपिततमसोर्मेललितयोः पुनीयान्मूर्धानं पुरहरपुरन्ध्रीचरणयोः भवानिद्रुह्येतां भवनिबिडितेभ्यो मम मुहुः तमो व्यामोहेभ्यस्तव जननि कामाक्षि चरणौ ययोर्लाक्षाबिन्दुस्फुरणधरणाद्धूर्जटिजटा कुटीरा शोणाङ्कं वहति वपुरेणाङ्ककलिका पवित्रीकुर्युर्नः पदतलभुवः पाटलरुचः परागास्ते पापप्रशमनधुरीणाः परशिवे कणं लब्धुं येषां निजशिरसि कामाक्षि विवशा वलन्तो व्यातन्वन्त्यहमहमिकां माधवमुखाः बलाकामालाभिर्नखरुचिमयीभिः परिवृते विनम्रस्वर्णारी विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षिस्फुटदलितबन्धूकसुहृदस्तटिल्लेखायन्ते तव चरणपाथोजकिरणाः सरागः सद्वेषः प्रसृमरसरोजे प्रतिदिनं निसर्गादाक्रामन् विबुधजनमूर्धानमधिकम् कथङ्कारं मातः कथय पदपद्मस्तव सतां नतानां कामाक्षि प्रकटयति कैवल्यसरणिं जपालक्ष्मी शोणो जनितपरमज्ञाननलिनी विकासव्यासङ्गो विफलितजगज्जाड्यगरिमा मनः पूर्वाद्रिं मे तिलकयतु कामाक्षितरसा तमस्काण्डद्रोही तव चरणपाथोजरमणः नमस्कुर्मः प्रेङ्खन् मणिकटकनीलोत्पलमहः पयोधौ रिङ्खद्भिर्नखकिरणफेनैर्धवलिते स्फुटं कुर्वाणाय प्रबलचलदौर्वानलशिखा कामाक्ष्या सततमरुणिम्ने चरणयोः शिवे पाशायेतामलघुनितमः कूपकुहरे दिनाधीशायेतां मम हृदयपाथोजविपिने नभो मासायेतां सरसकवितारीतिसरिति त्वदीयौ कामाक्षिप्रसृतकिरणौ देवि चरणौ निषक्तं श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः
समैर्जुष्टं शुद्धैरधरमिव रम्यैर्द्विजगणैः शिवे वक्षोजन्मद्वितयमिव मुक्ताश्रितमुमे त्वदीयं कामाक्षि प्रणतशरणं नौमि चरणम् नमस्या संसज्जन् नमुचि परिपन्थि प्रणयिनी निसर्गप्रेङ्खोलत्कुरलकुलकाला हि शबले नखच्छाया दुग्धो दधिपयसि ते वैद्रुमरुचां प्रचारं कामाक्षि प्रचुरयति पादाब्जसुषमाम् कदा दूरीकर्तुं कटुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्थिप्रियतमे क्षणात्ते कामाक्षि त्रिभुवनपरीतापहरणे पटीयां संलप्स्ये पदकमलसेवामृतरसम् ययोः सान्ध्यं रोचिः सततमरुणिम्ने स्पृहयते ययोश्चान्द्रीकान्तिः परिपतति दृष्ट्वा नखरुचिं ययोः पाकोद्रेकं पिपठिषति भक्त्या किसलयं मृदिम्नः कामाक्ष्या मनसि चरणौ तौ तनुमहे जगन्नेदं नेदं परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रसरणौ गवेष्यं कामाक्षि ध्रुवमकृतकानां गिरिसुते गिरामैदम्पर्यं तव चरणपद्मं विजयते कृतस्नानं शास्त्रामृतसरसि कामाक्षि नितरां दधानं वैशद्यं कलितरसमानन्दसुधया अलङ्कारं भूमेर्मुनिजनमनश्चिन्मयमहापयोधेरन्तस्थं तव चरणरत्नं मृगयते मनोगेहे मोहोद्भवति मिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विधत्तां कामाक्षि प्रसृमरतमो वञ्चनचणः क्षणार्धं सान्निध्यं चरणमणिदीपो जननि ते कवीनां चेतोवन् नखररुचिसम्पर्कि विबुधस्रवन्ति स्रोतोवत्पटुमुखरितं हंसकरवैः दिनारम्भश्रीवन्नियतमरुणच्छायसुभगं मदन्तः कामाक्ष्या स्फुरतु पदपङ्केरुहयुगम् सदा किं सम्पर्कात् प्रकृतिकठिनैर्नाकिमुकुटैः तटैर्निहारार्द्रेरधिकमणुना योगिमनसा विभन्ते सम्मोहं शिशिरयति भक्तानपि दृशाम् अदृश्यं कामाक्षि प्रकटयति ते पादयुगलम् पवित्राभ्यामम्ब प्रकृतिमृदुलाभ्यां तव शिवे पदाभ्यां कामाक्षि प्रसभमभिभूतैः सचकितैः
प्रवालैरम्भोजैरपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः चिरादृश्य हंसैः कथमपि सदा हंससुलभं निरस्यन्ती जाड्यं नियतजडमध्यैकशरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनं पयोजं कामाक्ष्याः परिहसति पादाब्जयुगळी सुराणामानन्दप्रबलनतया मण्डनतया नखेन्दुज्योत्स्नाभिर्विसृमरतमः खण्डनतया पयोजश्रीद्वेषव्रतरततया त्वच्चरणयोः विलासः कामाक्षि प्रकटयति नैशाकरदशाम् सितिम्ना कान्तीनां नखरजनुषां पादनलिनच्छवीनां शोणिम्ना तव जननि कामाक्षि नमने लभन्ते मन्दारग्रथितनवबन्धूककुसुमस्रजां सामीचिन्यं सुरपुरपुरन्ध्रीकचभराः स्फुरन्मध्ये शुद्धे नखकिरणदुग्धाब्धिपयसां वहन्नब्जं चक्रं दरमपि च लेखात्मकतया श्रितो मात्स्यं रूपं श्रियमपि दधानो निरुपमां त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नकश्रीसन्नद्धस्तबकनिचितस्वैश्च किरणैः पिशङ्गैः कामाक्षि प्रकटितलसत्पल्लवरुचिः सतां गम्यशङ्खे सकलफलदाता सुरतरुः त्वदीयः पादोऽयं तुहिनगिरिराजन्यतनये वषट्कुर्वन्माञ्जीरजकलकलैः कर्मलहरी हवींषि प्रोद्दण्डं ज्वलति परमज्ञानदहने महीयान् कामाक्षिस्फुटमहसि जोहोति सुधियां मनोवेद्यां मातस्तव चरणयज्वा गिरिसुते महामन्त्रं किञ्चिन्मणिकटकनादैर्मृदुजपन् क्षिपन् दिक्षु स्वच्छं नखरुचिमयं भास्मनरजः नतानां कामाक्षि प्रकृतिपटुरुच्चाट्य ममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदीते बोधेन्दौ तमसि नितरां जग्मुषि दशां दरिद्रां कामाक्षि प्रकटमनुरागं विदधति सितेनाच्छाद्याङ्गं नखरुचिपटेनाङ्घ्रियुगली पुरन्ध्री ते मातः स्वयमभिसरत्येव हृदयम् दिनारम्भः सम्पन्नलिनविपिनानामभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षि प्रकटपरमज्ञानशशिनः चकास्ति त्वत्पादोपरि
पादस्मरणमहिमा शैलतनये धृतच्छायं नित्यं सरसिरुहमैत्रीपरिचितं निधानं दीप्तीनां निखिलजगतां बोधजनकं मुमुक्षूणां मार्गप्रथनपटुकामाक्षिपदवीं पदन्ते पातङ्गीं परिकलयते पर्वतसुते शनैस्तीत्वा मोहाम्बुधिमथ समारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौधवलभीं लभन्ते निःश्रेणीमिव झटिति कामाक्षिचरणं पुरश्चर्याभिस्ते पुरमथनसीमन्तिनि जनाः प्रचण्डार्तिक्षोभप्रमथनकृते प्रातिभसिरत्प्रवाहप्रोद्दण्डी करणजलदाय प्रणमताम् प्रदीपाय प्रौढे भवतमसि कामाक्षि चरणप्रसादोन्मुख्याय स्पृहयति जनोऽयं जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यं यान्ति परिणतिदरिद्राणसुषमा गुणोत्कर्षान्माञ्जीरजकलकलैस्तर्जनपटुः प्रवालं कामाक्ष्याः परिहसति पादाब्जयुगली जगद्रक्षा दक्षा जलजरुचिशिक्षा पटुतरा समैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वैलीला लोला श्रुतिषु सुरपालादिमुकुटीतटी सीमा धामा तव जननि कामाक्षि पदयोः गिरां दूरौ चोरौ जडिमतिमिराणां कृतजगत्परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभवद्ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये अविश्रान्तं पङ्कं यदपि कलयन्यावकमयं निरस्यन् कामाक्षि प्रणमनजुषां पङ्कमखिलं तुलाकोटिद्वन्द्वं दधदपि च गच्छन्न तुलतां गिरां मार्गं पादो गिरिवरसुते लङ्घयति ते प्रवालं सव्रीलं विपिनविवरे वेपयति या स्फुरल्लीलं बाला तपमधिकबालं वदति या रुचिं सान्ध्यां वन्ध्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्यलहरी किरञ्ज्योत्स्नारीतिं नखमुकरुचा हंसमनसां वितन्वानः प्रीतिं विकचतरुणाम्भोरुहरुचिः प्रकाशश्रीपादस्तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचूडप्रियतमे नखाङ्कूरस्मेरत्युतिविमलगङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतममलमास्वाद्य नियतं
उदञ्चन्मञ्जीरस्फुरणमणिदीपे मम मनो मनोज्ञे कामाक्ष्याश्चरणमणिहर्म्ये विहरताम् भवां बोधौ नौकां जडिमविपिने पावकशिखाममर्त्येन्द्रादीनामधिमुकुटमुत्तं सकलिकां जगत्तापे ज्योत्स्नामकृतकवचः पञ्जरपुटे शुकस्त्रीं कामाक्ष्या मनसि कलये पादयुगलीम् परात्मप्राकाश्य प्रतिफलनचुञ्चुः प्रणमतां मनोज्ञस्त्वत्पादो मणिमुकुरमुद्रां कलयते यदीयां कामाक्षि प्रकृतिमसृणाशोधकदशां विधातुं चेष्टन्ते बलरिपुवधूटीकचभराः अविश्रान्तं तिष्ठन्नकृतकवचः कन्दरपुटीकुटीरान्तः प्रौढं नखरुचिसटालीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षितरसा तमोवेतण्डेन्द्रं तव चरणकण्ठीरवपतिः पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणां लास्यं तव ललितमालोक्य शनकैः नकश्रीभिस्मेरा बहुवितनुते नूपुररवैश्चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः सरोजं निन्दन्ती नखकिरणकर्पूरशिशिरा निषिक्ता मारारेर्मुकुटशशिरेखा हिमजलैः स्फुरन्ती कामाक्षिस्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली नतानां सम्पत्तेरनवरतमाकर्षणजपः प्ररोहत्संसारप्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षिस्मरहरमनो मोहनजपः पटीयान्नः पायात् पदनलिनमञ्जीरनिनदः वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृशानानन्द्यन्ते नलिनभवनारायणमुखाः प्रणामोद्यद्बृन्दारकमुकुटमन्दारकलिका विलोलल्लोलम्बप्रकरमयधूमप्रचुरिमा प्रदीप्तः पादाब्जद्युतिविततिपाटल्यलहरी कृशानुः कामाक्ष्या मम दहतु संसारविपिनम् वलक्षश्रीवृक्षाधिपशिशुसदृक्षैस्तव नखैः जिगृक्षुर्दक्षत्वं सरसिरुहभिक्षुत्वकरणे क्षणान्मे कामाक्षि क्षपितभवसङ्क्षोभगरिमा वचो वैचक्षण्यं चरणयुगली पक्ष्मलयतात् समन्तात् कामाक्षि क्षततिमिरसन्तानसुभगान्
अनन्ताभिर्भाभिर्दिनमनुदिगन्तान् विरचयन् अहन्ताया हन्ता मम जडिमदन्तावलहरिः विभिन्तां सन्तापं तव चरणचिन्तामणिरसौ दधानो भास्वत्ताममृतनिलयो लोहितवपुः विनम्राणां सौम्यो गुरुरपि कवित्वं च कलयन् गतौ मन्दो गङ्गाधरमहिषि कामाक्षि भजतां तमः केतुर्मातस्तव चरणपद्मो विजयते नयन्तीं दासत्वं नलिनभवमुख्यानसुलभप्रदानाद्दीनानाममरतरुदौर्भाग्यजननीं जगज्जन्मक्षेमक्षयविधिषु कामाक्षिपदयोर्धुरीणामीष्टेकस्तव भणितुमाहो पुरुषिकाम् जनोऽयं सन्तप्तो जननि भवचण्डांशुकिरणैः अलब्ध्वैकं शीतं कणमपि परज्ञानपयसः तमो मार्गे पान्थस्तव झटिति कामाक्षि शिशिरां पदाम्भोजच्छायां परमशिवजाये मृगयते जयत्यम्ब श्रीमन्नखकिरणचीनां शुकमयं वितानं बिभ्राणे सुरमुकुटसङ्घट्टमसृणे निजारुण्यक्षौमास्तरणवति कामाक्षि सुलभा बुधैः सम्मिन्नारी तव चरणमाणिक्यभवने प्रतीमः कामाक्षिस्फुरिततरुणादित्यकिरणश्रियो मूलद्रव्यं तव चरणमद्रीन्द्रतनये सुरेन्द्राशामापूरयति यदसौ ध्वान्तमखिलं धुनीते दिग्भागानपि च महसा पाटलयते महाभाष्यव्याख्या पटुशयनमारोपयति वा स्मरव्यापारेर्ष्या पिशुननिटिलं कारयति वा द्विरेफाणामध्यासयति सततं वाधिवसतिं प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेकाम्भस्रोतस्नपनपरिपाटी शिशिरिते समीभूते शास्त्रस्मरणहलसङ्कर्षणवशात् सतां चेतः क्षेत्रे वपति तव कामाक्षि चरणो महासंवित्सस्य प्रकरवरबीजं गिरिसुते दधानो मन्दारस्तबकपरिपाटीं नखरुचा वहन् दीप्तां शोणाङ्गुलिपटलचाम्पेयकलिकाम् अशोकोल्लासं नः प्रचुरयतु कामाक्षि चरणो विकासी वासन्तः समय इव ते शर्वदयिते नखांशु प्राचुर्यप्रसृमरमरालालिधवलः स्फुरन्मञ्जीरोद्यन्मरकतमः शैवलयुतः भवत्याः कामाक्षिस्फुटचरणपाटल्यकपटो
न दस्योणाभिज्ञो नगपतितनूजे विजयते धुनानं पङ्कौघं परमसुलभं कण्टककुलैः विकासव्यासङ्गं विदधदपराधीनमनिशं नखेन्दुज्योत्स्नाभिर्विशदरुचिकामाक्षि नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्रायद्रुह्यत्यलसगतिलीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्भोजद्वन्द्वं तव तदपि कामाक्षि हृदयं मुनीनां शान्तानां कथमनिशमस्मै स्पृहयते निरस्ता शोणिम्ना चरणकिरणानां तव शिवे समिन्धाना सन्ध्या रुचिरचलराजन्यतनये असामर्थ्यादेनं परिभवितुमेतत्समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादिक्षद्दाक्ष्यं तव चरणनामा गुरुरसौ मरालानां शङ्के मसृणगतिलालित्यसरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पाथोजं प्रतिदधति कामाक्षि कुतुकं दधानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजाधीशश्लाघा विधिषु विददद्भिर्मुकुलताम् रजो मिश्रैः पद्मैर्नियतमपि कामाक्षिपदयोः विरोधस्ते युक्तो विषमशरवैरिप्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचनौ विपिन्नानां श्रीमन् नलिनमसृणौ शोणकिरणौ मुनीन्द्राणामन्तःकरणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मादपि च परयोर्मुक्तिकरयोः नखश्रीभिर्ज्योत्स्ना कलिततुलयोस्ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तत्प्रोन्मीलन् नलिनमदयोरेव पदयोः स्वभावादन्योन्यं किसलयमपीदं तव पदं मृदिम्ना शोणिम्ना भगवति दधाते सदृशताम् वने पूर्वस्येच्छा सततमवने किं तु जगतां परस्येत्थं भेदस्फुरति हृदि कामाक्षि सुधियां कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान् प्रकृत्या ते शोणच्छविरपि च कामाक्षि चरणो मनीषा नैर्मल्यं कथमिव नृणां मांसलयते चलतृष्णा वीची परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिववामाक्षि परवान्
तितीर्षुः कामाक्षि प्रचुरतरकर्माम्बुधिममुं कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विशुष्यन्त्यां प्रज्ञा सरिति दुरितग्रीष्मसमयप्रभावेण क्षीणे सति मम मनः केकिनिषुचा त्वदीयः कामाक्षिस्फुरितचरणाम्भोदमहिमा नभो मासाटोपं नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनवलभीसीम्नि चरणप्रदीपे प्राकाश्यं दधति तव निर्धूततमसि असीमा कामाक्षि स्वयमलघुदुष्कर्मलहरी विघूर्णन्ती शान्तिं शलभपरिपाटीव भजते विराजन्ती शुक्तिर्नखकिरणमुक्ता मणिततेः विपत्पाथोराशौ तरिरपि नराणां प्रणमताम् त्वदीयः कामाक्षिध्रुवमलघुवह्निर्भववने मुनीनां ज्ञानाग्नेररणिरयमङ्घिर्विजयते समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्चीकलरवैः भवत्या भिन्दानो भवगिरिकुलं जृम्भिततमो बलद्रोही मातश्चरणपुरुहूतो विजयते वसन्तं भक्तानामपि मनसि नित्यं परिलसद्घनच्छायापूर्णं शुचिमपि नृणां तापशमनं नखेन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याश्चरणमधिकाश्चर्यकरणं कवीन्द्राणां नानाभणितिगुणचित्रीकृतवचः प्रपञ्चव्यापारप्रकटनकलाकौशलनिधिः अधः कुर्वन्नब्जं सनकभृगुमुख्यैर्मुनिजनैः नमस्यः कामाक्ष्याश्चरणपरमेष्ठी विजयते भवत्या कामाक्षिस्फुरितपदपङ्केरुहभुवां परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षिद्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कज्योतिषमितममता बन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानामप्यम्बस्मरणसमये त्वच्चरणयोः भ्रमन्मन्थक्ष्मा भृद्घुमुघुमितसिन्धुप्रतिभटाः प्रसन्नाः कामाक्षिप्रसभमधरस्पन्दनकराः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वा भणितयः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधः कर्तुं किमिव यतते केलिगमने
भवस्यैवानन्दं विदधदपि कामाक्षि चरणो भवत्यास्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं तां यत्यलसगतिवार्तास्वपि शिवे तदेतत्कामाक्षि प्रकृतिमृदुलं ते पदयुगं किरीटैः सङ्घट्टं कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मनोरङ्गे मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गं सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षि प्रकटयतु लास्यप्रकरणं रणन्मञ्जीराते चरणयुगली नर्तकवधूः परिष्कुर्वन् मातः पशुपतिकपर्दं चरणराट् पराचां हृत्पद्मं परमभणितीनां च मकुटं भवाख्ये पाथोधौ परिहरतु कामाक्षि ममता पराधीनत्वं मे परिमुषितपाथोजमहिमा प्रसूनैः सम्पर्कादमरतरुणी कुन्तलभवैः अभीष्टानां दानादनिशमपि कामाक्षि नमतां स्वसङ्गात् कङ्केलिप्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्तां सुरभिरिति पादो गिरिसुते महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तं स्वस्मिन् निजजनमनोरत्नमनिशं सरागस्योद्रेकात् सततमपि कामाक्षितरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलहरीशालिकणिकां समास्वाद्यश्रान्तं हृदयशुकपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धिथास्तव पदयुगी पञ्जरपुटे धुनानं कामाक्षिस्मरणलवमात्रेण जडिमज्वरप्रौढिं गूढस्थितिनिगमनैकुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तस्तव चरणसिद्धौषधमिदम् रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मथिततिमिराभ्यां नखरुचा निधेयाभ्यां पत्या निजशिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिनमृदुलाभ्यां गिरिसुते सुरागे राकेन्दुप्रतिनिधिमुखे पर्वतसुते चिराल्लभ्ये भक्त्या शमधनजनानां परिषदा मनोभृङ्गो मत्कः पदकमलयुग्मे जननि ते प्रकामं कामाक्षि त्रिपुरहर वामाक्षि रमतां शिवे संविद्रूपे शशिशकलचूडप्रियतमे शनैर्गत्या गत्या जितसुरवरेभ्ये गिरिसुते यतन्ते सन्तस्ते चरणनलिनालानयुगले सदा बद्धं चित्तप्रमदकर्यूथं दृढतरं
यशस्सूते मातर्मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशद्ग्रन्थिं शिथिलयति किं किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणतिपरिपाटी चरणयोः मणीषां माहेन्द्रीं ककुभमिव ते कामपि दशां प्रधत्ते कामाक्ष्याश्चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्दा कवयतां परीपाकं धत्ते परिमलवती सूक्तिनलिनी पुरा मारारातिः पुरमजयदम्बस्तव शतैः प्रसन्नायां सत्यां त्वयि तु हि न शैलेन्द्रतनये अतस्ते कामाक्षिस्फुरतु तरसा कालसमये समायाते मातर्मम मनसि पादाब्जयुगलम् पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिबृढे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षि प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्ष्याश्चरणनलिनस्तोत्रशतकं जपेन्नित्यं भक्त्या निखिलजगदाह्लादजनकं स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगान् परिणमति चिद्रूपकलया। हरिः ॐ श्रीजगदम्बार्पणमस्तु।